महालक्ष्मी नमस्तुभ्यं नमस्तुभ्यं सुरेश्वरी हरिद्रियं नमस्तुभ्यं नमस्तुभ्यं दयानिधि ओं त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनं वा उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीमां प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्ययं